ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. హిరణ్యవర్ణాం హరిణీం సువర్ణరజతస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మఆవహ. తాం మఆవహ జాతవేదో లక్ష్మీర్మనపగామినీం. యస్యాం హిరణ్యం విందేయం కామస్వం పురుషానహం. అశ్వపూర్వాం రథమధ్యాం హస్తినాదప్రబోధినీం. శ్రియం దేవీముపహ్వయే శ్రీర్మహాదేవీ జుషతాం. तां सोऽस्मितां हिरण्यः प्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं. पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं. चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम्. तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे. आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः. तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः. उपैतु मां देवसखः कीर्तिश्च मणिना सह. प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे. क्षुत्पिपासामदां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्. अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात्. गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम्. ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं. मनसः काममकूतिं वाचः सत्यमशीमहि. पशूनां रूपमन्नस्य मयि श्रीर्षयतां यशः. कर्दमेन प्रजा भूता मयि सम्भव कर्दमा. श्रियं वासय मे कुले मातरं पद्ममालिनीम्. आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे. निच देवीं मातरं श्रियं वासय मे कुले. आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं. चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मआवह. आर्द्रां यःकरिणीं यष्टिं सुवर्णां हेममालिनीं. सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मआवह. तां मआवह जातवेदो लक्ष्मीर्मनपगामिनीं. यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम्. यशुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम्. श्रियः पञ्चदश चञ्चश्रीकामाः सततं जपेत्. पद्मानने पद्मऊरु पद्माक्षी पद्मसम्भवे. त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम्. अश्वदायी च गोदायी धनदायी महाधने. धनं मे जुषतां देवी सर्वकामांश्च देहि मे. पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी. विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधत्स्व. पुत्रपौत्रधनं धान्यं हस्त्यश्वादिगवे रथं. प्रजानां भवसि माता आयुष्मन्तं करोतु मां. धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः. धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते. वैनतेय सोमं पिबतु वृत्रः. सोमं धनस्य सोमिनो भक्ष्यं दधातु सोमिनीः. न क्रोधो न च मात्सर्यन्न लोभो नाशुभामतिः. भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे. यौश्च चन्द्रार्कनक्षत्रे खन्दिशो भोर्महोदधिः.
भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं भवेत् सदा। वर्षन्तु ते विभावरिदिवो अभ्रस्य विद्यतुः रोहन्तु सर्वबीजान्यव ब्रह्मद्विषो जहि। या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरा वर्तनाभिस्तरभरनमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रियैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवः ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीर्सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना भव सर्वदा। वराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं ताम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सरसिजनिलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। विष्णुपत्नीं क्षमां देवीं माधवीं माधवीप्रियां विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णोः प्रियसखीं देवीं नमाम्यच्युतवल्लभां। महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीवर्चस्यमायुष्यमारोग्यमाविधात्मवमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगारिदारिद्र्यपापक्षुधपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रिये जातः श्रियम् आनीर्याय श्रियं वयोजरीतृभ्यो दधाति श्रियं वसाना अमृतत्वमायन् भवन्ति सत्यासमिधा मितद्रौः श्रिय एवैनं तच्छ्रियमादधाति सन्ततमृचावशकृत्यं सन्तत्यै सन्धीयते प्रजया पशुभिर्य एवं वेद। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री महालक्ष्मी अर्पणमस्तु।